ॐ अथ श्रीबटुकभैरवस्तोत्रम्। वन्दे बालं स्फटिकसदृशं कुन्तलोद्भासिवक्त्रं दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवसनं सुप्रसन्नं महेशं हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गौ अथ मानसपूजनम्। ॐ लं पृथ्वीतत्त्वात्मकं गन्धं श्रीमदापदुद्धारणबटुकभैरवप्रीतये समर्पयामि। ॐ हं आकाशतत्त्वात्मकं पुष्पं श्रीमदापदुद्धारणबटुकभैरवप्रीतये समर्पयामि। ॐ यं वायुतत्त्वात्मकं धूपं श्रीमदापदुद्धारणबटुकभैरवप्रीतये घ्रापयामि। ॐ रं अग्नितत्त्वात्मकं दीपं श्रीमदापदुद्धारणबटुकभैरवप्रीतये निवेदयामि। ॐ सं सर्वतत्त्वात्मकं ताम्बूलं श्रीमदापदुद्धारणबटुकभैरवप्रीतये समर्पयामि। अथ स्तोत्रम्। ॐ ह्रीं भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसाशी खरपराशि स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धसेवितः कंकालः कालशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बहुवेषश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शूरो हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शकीशकः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतिकः जृम्भणो मोहनहस्तं भीमारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मण्डभूषितः बलिभुग्बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकिद्वसी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरिति वही अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः सुधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नजे भये बन्धने च महाघोरे पठेत् स्तोत्रमनन्यधीः सर्वं प्रशममायाति भयं भैरवकीर्तनात्।